अथ सप्तमः सर्गः। ज्ञातिदासीयतो जाता कैकेय्या तु सहोषिता प्रासादम् चन्द्रसङ्काशमारुरोहयदृच्छया सिक्तराजपथाम् कृत्स्नाम् प्रकीर्णकमलोत्पलाम् अयोध्याम् मन्थरा तस्मात् प्रासादादन्ववैक्षत पताकाभिर्वरार्हाभिर्ध्वजैश्च समलङ्कृता सिक्ताम् चन्दनतोयैश्च शिरस्नातजनैर्युताम् माल्यमोदकहस्तैश्च द्विजेन्द्रैरभिनादिताम् शुक्लदेवगृहद्वाराम् सर्ववादित्रनादिताम् सम्प्रहृष्टजनाकीर्णाम् ब्रह्मघोषनिनादिताम् प्रहृष्टवरहस्त्यश्वाम् सम्प्रनर्दितगोवृषाम् हृष्टप्रमुदितैः पौरैरुच्छ्रितध्वजमालिनीम् अयोध्याम् मन्थरा दृष्ट्वा परम् विस्मयमागता सा हर्षोत्फुल्लनयनाम् पाण्डुरक्षौमवासिनीम् अविदूरे स्थिताम् दृष्ट्वा धात्रीम् पप्रच्छ मन्थरा उत्तमेनाभिसंयुक्ता हर्षेणार्थपरा सती राममाता धनम् किन्नु जनेभ्यः सम्प्रयच्छति अतिमात्रम् प्रहर्षः किम् जनस्यास्य च शंसमे कारयिष्यति किम् वापि सम्प्रहृष्टो महीपतिः विदीर्यमाणा हर्षेण धात्री तु परया मुदा आचचक्षेथ कुब्जायै भूयसीम् राघवे श्रियम् श्वः पुष्येण जितक्रोधम् यौवराज्येन चानघम् राजा दशरथो राममभिषेक्ता हि राघवम् धात्र्यास्तु वचनम् श्रुत्वा कुब्जा क्षिप्रममर्षिता कैलासशिखराकारात् प्रासादादवरोहता सा दह्यमाना क्रोधेन मन्थरा पापदर्शिनी शयानामेव कैकेयीमिदम् वचनमब्रवीत् उत्तिष्ठ मूढे किम् शेषे भयम् त्वामभिवर्तते उपप्लुतमघौघेन नात्मानमवबुध्यसे अनिष्टे सुभगाकारे सौभाग्येन विकत्थसे चलम् हि तव सौभाग्यम् नद्याः स्रोत इवोष्णगे एवमुक्ता तु कैकेयी रुष्टया परुषम् वचः कुब्जया पापदर्शिन्या विषादमगमत्परम् कैकेयी त्वब्रवीत् कुब्जाम् कच्चित् क्षेमम् न मन्थरे विषण्णवदनाम् हि त्वाम् लक्षये भृशदुःखिताम् मन्थरा तु वचः श्रुत्वा कैकेय्या मधुराक्षरम् उवाच क्रोधसंयुक्ता वाक्यम् वाक्यविशारदा सा विषण्णतरा भूत्वा कुब्जा तस्याम् हितैषिणी विषादयन्ती प्रोवाच भेदयन्ती च राघवम् अक्षयम् सुमहद्देवि प्रवृत्तम् त्वद्विनाशनम् रामम् दशरथो राजा यौवराज्येऽभिषेक्ष्यति सास्म्यगाधे भये मग्ना दुःखशोकसमन्विता दह्यमानानलेनेव त्वद्धितार्थमिहागता तव दुःखेन कैकेयी मम दुःखम् महद्भवेत् त्वद्वृद्धौ मम वृद्धिश्च भवेदिह न संशयः नराधिपकुले जाता महिषी त्वम् महीपतेः उग्रत्वम् राजधर्माणाम् कथम् देवि न बुध्यसे धर्मवादी शठो भर्ता श्लक्ष्णवादी च दारुणः शुद्धभावेन जानीषे तेनैव मतिसन्धिता उपस्थितः प्रयुञ्जानस्त्वयि सान्त्वमनर्थकम् अर्थेनैवाद्यते भर्ता कौसल्याम् योजयिष्यति अपवाह्यतु दुष्टात्मा भरतम् तव बन्धुषु काल्ये स्थापयिता रामम् राज्ये निहतकण्टके शत्रुः पतिप्रवादेन मात्रेव हितकाम्यया आशीविष इवाङ्गेन बाले परिधृतस्त्वया यथा हि कुर्याच्छत्रुर्वा सर्पो वा प्रत्युपेक्षितः राज्ञा दशरथेनाद्य सपुत्रा त्वम् तथा कृता पापेनानृतसान्त्वेन बाले नित्यम् सुखोचिता रामम् स्थापयता राज्ये सानुबन्धा हता ह्यसि सा प्राप्तकालम् कैकेयी क्षिप्रम् कुरु हितम् तव त्रायस्व पुत्रमात्मानम् माम् च विस्मयदर्शने मन्थराया वचः श्रुत्वा शयनात् सा शुभानना
उत्तस्थौ हर्षसम्पूर्णा चन्द्रलेखेव शारदी अतीव सा तु सन्तुष्टा कैकेयी विस्मयान्विता दिव्यमाभरणम् तस्यै कुब्जायै प्रददौ शुभम् दत्त्वा त्वाभरणम् तस्यै कुब्जायै प्रमदोत्तमा कैकेयी मन्थराम् हृष्टा पुनरेवाब्रवीदिदम् इदम् तु मन्थरे मह्यमाख्यातम् परमम् प्रियम् एतन्मे प्रियमाख्यातम् किम् वा भूयः करोमि ते रामे वा भरते वाहम् विशेषम् नोपलक्षये तस्मात्तुष्टास्मि यद्राजा रामम् राज्येऽभिषेक्ष्यति न मे परम् किञ्चिदितो वरम् पुनः प्रियम् प्रियार्हे सुवचम् वचोऽमृतम् तथा ह्यवोचस्त्वमतः प्रियोत्तरम् वरम् परम् ते प्रददामि तम् वृणु इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 7मः सर्गः।